सर्वेभ्यः नमो नमः। अद्य अहं डॉक्टर अनिल कुमार शर्मा, प्राध्यापकः राजकीय वरिष्ठोपाध्याय संस्कृत विद्यालयः विराटनगरम्। प्रिय संस्कृत बालकाः, अद्य वयं वरिष्ठोपाध्याय कक्षायां संस्कृत वाङ्मयादर्श इति पुस्तकान्तर्गतं यत् नीतिशतकम् अस्ति तस्य अग्रिमान् श्लोकान् पठामः। तत्र प्रथमः श्लोकः वर्तते, एके सत्पुरुषाः परार्थ घटका स्वार्थं परित्यजये सामान्यास्तु परार्थमुद्यमभृता स्वार्था विरोधेन ये मानुष राक्षसा परहितं स्वार्थाय निघ्नन्ति ये तु घ्नन्ति निरर्थकं परहितं ते के न जानीमहे। एके सत्पुरुषाः परार्थ घटका स्वार्थं परित्यजये सामान्यास्तु परार्थमुद्यमभृत स्वार्था विरोधेन ये ते मानुष राक्षसा परहितं स्वार्थाय निघ्नन्ति ये तु घ्नन्ति निरर्थकं परहितं ते के न जानीमहे। एके सत्पुरुषाः परार्थ घटका स्वार्थं परित्यजये सामान्यास्तु परार्थमुद्यमभृत स्वार्था विरोधेन ये ते मानुष राक्षसा परहितं स्वार्थाय निघ्नन्ति ये तु घ्नन्ति निरर्थकं परहितं ते के न जानीमहे। अत्र प्रसंगः वर्तते, प्रस्तुते श्लोके कविः व्यापारक्रमेण मनुष्याणाम् उत्तमादि श्रेणी विभाजनं वर्णयति। प्रियछात्राः, अस्मिन् संसारे केचन उत्तमाः जनाः भवन्ति, केचन मध्यमाः भवन्ति, केचन अधमाः भवन्ति, केचन इतोपि नीचतः अपि नीचाः भवन्ति। तेषां विषये अस्मिन् श्लोके भगवता भर्तृहरिणा बहु सम्यक् वर्णनं कृतमस्ति। अत्र पदच्छेदं पश्यामः, एके सत्पुरुषाः। सत्पुरुषाः इत्यत्र सन्तश्चेते पुरुषाः, सत्पुरुषाः कर्मधारय समासे अस्ति। अत्र परार्थघटका, परेषाम् अर्थः परार्थः, परेभ्य अर्थः परार्थः, परार्थे परार्थस्य घटकाः अथवा परेषाम् अर्थस्य घटकाः, परेषाम् अर्थः परार्थः, परार्थस्य घटकाः परार्थघटकाः, स्वस्य अर्थं स्वार्थं, यस्वस्मै अर्थं स्वार्थं, परिउपसर्गपूर्वक त्यज धातु ल्यप् प्रत्ययेन परित्यज्य ये सामान्याः तु सत्त्वविसर्गः अस्ति अत्र, परार्थं उद्यम भृत है, उद्यम विभर उद्यमम विभर्तित शील उद्यम भृत, ते उद्यम भृत उपसमासे अस्ति। स्वार्थ अविरोधेन, स्वार्था विरोधेन इत्यत्र दीर्घ संधि वर्तते। ये ये यौ ये प्रथमाया बहुवचनम यद शब्दस्य, ते अमि इत्यत्र पूर्वरूप संधि अस्ति। मानुष राक्षसाः, मानुषाश्च ते राक्षसाः, मानुष राक्षसाः अथवा मानुषेषु राक्षसाः इव मानुष राक्षसाः एवं समासः तत्पुरुषः। परेभ्य हितं परहितं
अथवा परेशाम हितम परहितम एवं समास है। स्वार्थाय निउपसर्ग पूर्वक हन धातु लट लकार प्रथम पुरुष बहुवचने निघ्नन्ति ये तु घ्नन्ति परहितम निरर्थकम परहितम ते के न जानीमहे इत्यत्र अन्वयं पश्यामः। ये स्वार्थं परित्यज्य प्रथम चरण एव अस्ति अंतिम पदम ये स्वार्थं परित्यज्य परार्थ घटकाः ये एके सत्पुरुषाः। पुनः ये स्वार्थ अविरोधेन स्वार्था विरोधेन द्वितीय चरणे पश्यन्तु ये स्वार्था विरोधेन परार्थं उद्यम धृतः ते तु सामान्याः ये स्वार्थाय परहितं निघ्नन्ति ते अमि मानुष राक्षसाः। ये तु निरर्थकं चतुर्थे चरणे ये तु निरर्थकं परहितं घ्नन्ति ते के न जानीमहि। अत्र व्याख्यानं कुर्मः। ये नाम वर्ण्यमानाः पुरुषाः स्वार्थं स्वकीयं प्रयोजनं परित्यज्य त्यक्त्वा स्वकीय कार्यं त्यक्त्वा परार्थ घटका परेषां प्रयोजन साधकाः सन्ति ते पुमांसः तादृशाः मनुष्याः एके अद्वितीयाः सत्पुरुषाः पुरुषोत्तमाः भवन्ति उत्कृष्टश्रेण्याः पुरुषाः भवन्ति। ये स्वार्थं परित्यज्य परार्थे लग्नः भवन्ति परस्य परेषां प्रयोजनानि साधयन्ति ते उत्तम श्रेण्याः पुरुषाः भवन्ति। द्वितीयं सामान्यः के सन्ति तस्य कृते उक्तमस्ति ये स्वार्थाविरोधेन ये स्वकीय प्रयोजनस्य अविरोधेन अर्थात् निर्वाह स्वय प्रयोजन निर्वाह तत्परत्वेन स्वार्थस्य अविरोधेन परार्थं परप्रयोजन साधनार्थं उद्यम भृतः उद्यमं बिभ्रति तादृशाः परार्थं उद्योग भागिनः उद्योग भाजः ते सामान्यः भवन्ति। एतस्य तात्पर्यमस्ति ये स्वकीय प्रयोजनमपि साधयन्ति अन्येषामपि प्रयोजनं साधयन्ति ते सामान्य कोटिकाः जनाः भवन्ति। पुनश्च ये तु सामान्यः ये स्वार्थाय परहितं निघ्नन्ति ये वर्ण्यमानाः पुरुषाः स्वार्थाय स्वकीय प्रयोजनाय परहितं निघ्नन्ति परेषां हितं नाशयन्ति ते अमी ते के सन्ति ते अमी मानुष राक्षसाः मानुषेषु राक्षसाः इव सन्ति। ये जनाः स्वार्थाय अर्थात् स्वकीय प्रयोजनाय परहितं परकल्याणं निघ्नन्ति अर्थात् विनाशयन्ति ते अमी वक्ष्यमाणाः पुरुषाः मानुषेषु राक्षसः इव भवन्ति नरपिशाचः अधम कोटिभाजः भवन्ति। किन्तु ये तु ये वर्ण्यमानाः मनुष्याः निरर्थकं प्रयोजनं विना प्रयोजनं विनोद्देश्यं परहितं अन्येषां हितं अन्येषां कार्यम् अभीष्टं घ्नन्ति घातयन्ति नाशयन्ति ते पुरुषाः पुमांसः के कीदृशाः कथं भूताः सन्ति न जानीमहे वयं न जानीमः। अर्थात् अत्र चतुर्प्रकारकाणां मनुष्याणां चर्चा भर्तृहरिणा कृता अस्ति। उत्तमकोटि अत्र भावार्थं पश्यामः उत्तमकोटिभाजः अर्थात् पुरुषोत्तमाः भवन्ति ते स्वार्थं विहाय परहितसाधनरताः भवन्ति। अपरे मध्यमकोटिभाजः पुरुषाः स्वार्थहित आनुकूल्येन परहितप्रयोजनसम्पादकाः भवन्ति अर्थात् स्वकीयहितमपि साधयन्ति परप्रयोजनमपि साधयन्ति ते भवन्ति मध्यमकोटिकाः। अधमकोटिभाजः मनुष्यः राक्षसप्रकृतयः मनुष्यः भवन्ति ये स्वार्थाय
पर कल्याण घातक पर प्रयोजन नाशक भवन्ति। किंतु ये जनाः व्यर्थमेव स्वकीय कार्यमपि न सिद्ध्यति पुनरपि निष्प्रयोजनमेव परहित विनाशकः भवन्ति ते परम नीचाः परम अधमाः कथं भूताः सन्ति कीदृशाः सन्ति इति वयं कवयः अपि न विद्मः न जानीमः। इति एतस्य श्लोकस्य भावार्थः। व्याकरणस्य चर्चा अस्माभिः पूर्वं कृता एव। कोशः एके मुख्यान्य केवलाः एक है मुख्य है अन्य है केवल है इति परस्परं पर्यायः सन्ति। अर्थोभिधेयैर्वस्तु प्रयोजन निवृत्तिषु इति पर्यायः सन्ति। अत्र शार्दूल विक्रीडितं नामकं छन्दः अस्ति। वर्णसाम्यम् अदृश्यते अत्र अनुप्रासः अलङ्कारः यतो हि सर्वत्र मनुष्यराक्षसा परहितं स्वार्थाय सत्पुरुषा परार्थ घटका स्वार्थम परित्यज्य एवं प्रतीयते यत् वर्णानां साम्यम् अस्ति वर्णानां आवृत्ति अस्ति अत्र अतः अत्र अनुप्रास नामकः अलङ्कारः अस्ति। अग्रिमं श्लोकं पठामः। क्षीरेणात्मगतोदकाय हि गुणा दत्ता पुरा तेखिलाः। दत्ता पुरा तेखिला क्षीरे तापमवेक्षते न पयसा स्वात्मा कृशा नौहुत। गन्तुं पावकमुन्मनस्तदभवत् दृष्ट्वा तु मित्रापदं युक्तं तेन जलेन शाम्यति सतां मैत्री पुनस्त्वीदृशी। क्षीरेणात्मगतोदकाय हि गुणा दत्ता पुरा तेखिलाः। क्षीरोत्तापमवीक्षते न पयसा स्वात्मा कृशा नौहुत। गन्तुं पावकमुन्मनस्तदभवत् दृष्ट्वा तु मित्रापदं युक्तं तेन जलेन शाम्यति सताम् मैत्री पुनस्त्वीदृशी। पुनरेकवारं गायामः। क्षीरेणात्मगतोदकाय हि गुणाः दत्ता पुरा तेखिलाः। क्षीरोत्तापमवेक्षते न पयसा स्वात्मा कृशा नौहुतः। गन्तुं पावकमुन्मनस्तदभवत् दृष्ट्वा तु मित्रापदं युक्तं तेन जलेन शाम्यति सतां मैत्री पुनस्त्वीदृशी। अत्र प्रसङ्गः अस्ति। प्रस्तुते श्लोके कविः वर्णयति यत् सज्जनानां मित्रतायाः लक्षणं नीरक्षीरस्वरूपेण भवति। सज्जनानां मित्रता नीरक्षीरवत् भवति इति अत्र श्लोके बहु सम्यक्तया बहु सम्यक् उदाहरणपूर्वकम् अत्र वर्णनं कविना कृतमस्ति। तद्वयं पठामः। अत्र पदच्छेदः अस्ति क्षीरेणात्म अत्र दीर्घसन्धिः अस्ति। आत्मगत उदकाय आत्मगतोदकाय अत्र गुणः अस्ति। हि गुणा दत्ता पुरा तेखिला ते धन अखिलाः अत्र पूर्वरूप संधि अस्ति एङ्गे पदान्तदति द्वारा। क्षीरोत्तापम क्षीर उत्तापम अत्र गुण संधि अस्ति। उदतापम उत्तापम अत्र चर्त्र संधि अस्ति। तापम
अव ईक्ष अवेक्ष अत्र गुणसंधि ल्यप् प्रत्ययस्ति अत्र तेन पयसा स्व आत्मा स्वात्मा दीर्घ संधि अस्ति अत्र कृषाणु कृषाणु शब्दस्य सप्तमी एकवचने रूपं गुरौवत् हुतः गन्तुं पावकं उन्मनः उद्गतं मनः यस्य सः उन्मनः उन्मना नपुंसकलिंगे उन्मनः तद अभवत् उन्मनस्तद सत्व संधि अस्ति उन्मनः तद अभवत् तद अभवत् जस्तु संधि दृष्ट्वा तु मित्रापदं मित्रस्य आपदं मित्रापदं दीर्घ संधि अस्ति अत्र पुनः षष्ठी समासः इति अस्ति तत्पुरुषः युक्तं युज धातु तय प्रत्यय युक्तं तेन जलेन शाम्यति सतां मैत्री तु पुनः तु पुनस्तु सत्व संधि तु ईदृशी त्विदृशी इकोयंची द्वारा अत्र यण अस्ति यण कार्यं भवति अत्र अन्वयं पश्यामः पुरा क्षीरेण आत्मगत उदकाय अखिलाः ते गुणा ही दत्ताः पुरा क्षीरेण आत्मोदकाय अखिलाः ते गुणा दत्ताः तेन पयसा द्वितीय चरणे पश्यन्तु तेन पयसा क्षीरोत्तापम अवेक्ष क्षीरोत्तापम अवेक्ष स्वात्मा कृशानव होते हैं तृतीय चरणे पश्यन्तु तद मित्रापदं दृष्ट्वा तदभवत् इत्यत्र अस्ति तद मित्रापदं दृष्ट्वा पावकं गन्तुं उन्मनः अभवत् तेन जलेन युक्तं शाम्यते सतां मैत्री पुनः तु ईदृशी भवति व्याख्यानं कुर्मः पुरा अर्थात् पूर्वसमये प्राक्काले क्षीरेण पूर्वसमये प्रथमं क्षीरेण अर्थात् दुग्धेन हि निश्चयेन आत्मगत उदकाय आत्मनि विद्यमानं यत् उदकम् अस्ति तस्मै उदकाय जलाय जले मिश्रित दुग्धे मिश्रित जलाय सम्मिश्रित जलाय अखिलाः सर्वे ते प्रसिद्धाः गुणाः धवलता मधुरता आदि गुणाः दुग्धे प्रिय छात्राः धवलता गुणः भवति माधुर्यं भवति किंतु दुग्धे यदा जलस्य मिश्रणं क्रियते तदा जलमपि धवलं भवति मधुरं भवति तो सर्वप्रथमं किं भवति दुग्ध द्वारा दुग्धेन आत्मगत उदकाय स्वस्मिन् मिश्रित जलाय अखिलाः अर्थात् सर्वे विश्वे ते प्रसिद्धाः गुणाः धवलता मधुरता आदि गुणाः हि निश्चितं निश्चयेन दत्ताः संपादिताः सर्वप्रथमं दुग्धं किं करोति स्वयं मिश्रित जलाय सर्वाणि सर्वेपि गुणाः तस्मै तेन दत्ताः तेन किं भवति तेन दुग्धमिश्रितेन पयसा अर्थात् जलेन अत्र पयसा इत्यस्य तात्पर्यमस्ति जलं पयसा क्षीरे दुग्धे उत्तापम् अवेक्ष अग्निसन्तापम् उद्गतम् उन्नतम् तापम् सन्तापम् अवेक्ष दृष्ट्वा यदा अग्निमध्ये दुग्धस्य उष्णीकरणं भवति तो दुग्धं उपरि आगच्छति अग्निसत्तापं दृष्ट्वा अवलोक्य स्वात्मा स्वशरीरं कृशानौ अग्नौ हुतः प्रक्षिप्तः यदा दुग्धः उपरि गच्छति तदा किं भवति तस्य उत्तापं दृष्ट्वा अवलोक्य स्वात्मा स्वशरीरं कृशानौ अग्नौ हुतः प्रक्षिप्त है तत् अग्निना तप्तं क्षीरं मित्रापदं मित्रस्य आपदं जलस्य संशोष रूपां विपत्तिं दृष्ट्वा विलोक्य अर्थात् वाष्परूपेण जलं स्रवति
वाष्परूपेण परिवर्तितं भवति, आत्मानं नाशयति जलम्। पुनः किं भवति? तत् अग्निना तप्तं क्षीरं मित्रापदं जलस्य संशोषरूपां विपत्तिं दृष्ट्वा अवलोक्य विलोक्य पावकम् अनलं गन्तुं प्रवेष्टुम् उन्मनः उत्कंठितम् अभवत्। संजातः तेन दुग्धमिश्रितेन जलेन वारिणा युक्तं मिश्रितं सत् शाम्यति शांतं भवति शीतलं भवति। अर्थात यदा तस्य उपरि आगच्छति दुग्धं, तस्य उपरि शीतलं जलं यदि क्षिप्यते पात्यते तर्हि तत् दुग्धं पुनः शीतलं भवति, नीचे आगच्छति। तु किन्तु पुनः निश्चयेन भूयः सतां सज्जनानां मैत्री मित्रता ईदृशी परस्परं सहयोगशीला सापेक्षा स्थिरा च भवति। भवन्तः एकवारं पुनः जानन्तु, सर्वप्रथमं किं भवति, यत् दुग्धमस्ति, दुग्धे दुग्धं किं करोति, सर्वप्रथमं दुग्धं क्षीरेण शीतवाधुर्य शुक्लतादि सर्वान् गुणान् जलाय समर्पयति। एकं समर्पणं प्रथमं दुग्धद्वारा क्रियते, जलाय शीतलता मधुरता इत्यादि गुणा जलाय समर्पिताः। पश्चात् यदा दुग्धे जलं मिश्रितं भवति तेन जलेन यदा दुग्धस्य दाहक्रिया भवति, उष्णीकरणं यदा क्रियते तो दुग्धं दहति, ज्वलनं प्राप्नोति, तदा प्रथमं आत्मा एव दग्धः भवति। अर्थात् जलस्य दहनं पूर्वं भवति वाष्परूपेण, तो वाष्परूपेण आत्मानं अग्नौ ज्वालयति किं जलम्। क्षीरम् अर्थात् दुग्धं किं करोति, जलस्य शोषणक्रियाम् अर्थात् मित्रस्य आपदं दृष्ट्वा किं मित्रस्य नाशः चलति, वाष्परूपेण मित्रं नश्यति, तद्दृष्ट्वा पावकं गन्तुम् उत्कण्ठितम् उफान रूपेण, यदा जल अग्निसंतापः भवति तर्हि उफान आगच्छति दुग्धे, उद्धरणं भवति, उपरि यदा दुग्धम् आगच्छति और आत्मानम् अग्निमध्ये प्रवेष्टुमिच्छति दुग्धम्, किं मित्रं कष्टे अस्ति अतः मया आत्मानं कृशानौ आहुतव्यम् इति विचार्य। किन्तु यदा पुनः शीतलजलसंयोगः क्रियते, शीतलजलस्य निपातनं दुग्धे क्रियते, तर्हि जलं दुग्धं पुनः उपरिष्टात् नीचे आगच्छति, शान्तं भवति। एतत् उक्तं सज्जनानां मैत्रिता मित्रता मैत्रीभावः एतादृशः एव भवति, परस्पर सहयोगशीलः एव भवति इति अत्र बहु सम्यक् रीत्या सोदाहरणं वर्णितम्। अस्य भावार्थे अस्ति, दुग्धे यदा जलं मिलति तदा सर्वप्रथमं क्षीरेण शीत माधुर्य शुक्लतादय सर्वे आत्मगुणाः जलाय समर्पिताः, प्रथमं मित्रता कृता तेन। तेन क्षीरमिश्रितेन जलेनापि क्षीरदाहे प्रथमं आत्मा एव दग्धः। क्षीरं तु जलस्य शोषणरूपं मित्रापदं दृष्ट्वा पावकं गन्तुम् उत्कण्ठितम् अभवत्। यदा पुनः क्षीरस्य जलेन संयोगः भवति तदा क्षीरम् अर्थात् दुग्धं शान्तं शीतलं भवति। उक्तमेव सज्जनानां मित्रता ईदृशी परस्पर सहयोगशीला स्थिरा भवति। अतः प्रिय बालकाः, भवन्तः यदि परस्परं मित्रतां कुर्वन्ति चेत् समर्पणभावनया कर्तव्या, यथा दुग्धस्य समर्पणं जलाय जलस्य समर्पणं दुग्धाय भवति, तद्वदेव भवन्तः अपि समर्पणभावेन मित्रतां कुर्वन्तु, स्वार्थभावेन मित्रतां कदापि न कुर्वन्तु। एतदेव विचिन्त्य भवतां पाठ्यक्रमे एषः श्लोकः योजितः अस्ति। व्याकरणं पुरा पुर का पुरा कै प्रत्यय टाप करणेन पुरा दत्तात् दाधात् दुदाय दारण दुदाय दाने इति धातोक्तः प्रत्यये दत्ताः। क्षीरोत्तापं क्षीर उदतप घय द्वितीयायाम् एकवचने अवेक्ष अव ईक्ष ल्यप हु धातु तय प्रत्यय हुतः। दृश धातु तय प्रत्वा प्रत्यय दृष्ट्वा। पूय पवने धातु णवुल करणेन युवर्णाक अककरणेन पावकः द्वितीया एकवचने पावकम्।
गंतुम गम धातु तुमन प्रत्यय गंतुम उन्मन है उदुपसर्ग पूर्वक मन शब्द है अस्ति अत्र उद्मन है उन्मन है नासिक संधि अस्ति। युज धातु तय प्रत्यय युक्तम सताम अस धातु क्षत्रिय प्रत्यय सताम षष्ठी बहुवचने अस्ति। कोशे अस्ति अत्र सरिलम कमलम अत्र तय नास्ति तय लिखितम अस्ति पुस्तके तय प्रत्यय नास्ति सताम इत्यत्र क्षत्रिय प्रत्यय सत्र सन संतौ संत है संतम संतौ सत है सता सभ्याम सद्भि सते सभ्याम सभ्य है सतः सद्भ्याम सद्भ्य है सतः सतो सताम सती सतो सत्सु षष्ठी भूवचनम रूपम अस्ति। कोश है अमरकोशस्य चर्चा क्रियते चेत् सलिलं कमलं जलं पर्याया सन्ति कीलालं पयः एतदपि अग्निर्वैश्वानरो वह्निः एते अग्निः वैश्वानरः वह्निः इति पर्यायः उत्क उन्मनाः उत्कः पुनः उन्मना इति अस्ति। शार्दूल विक्रीडितं नामकमत्र गेयं छन्दः अस्ति समासोक्ति अत्र संक्षिप्तरूपेण बहु विस्तृतं विषयमत्र कवि वर्णयति समासोक्ति अस्ति अर्थान्तरन्यासः अपि अस्ति यतो हि अन्तिम वाक्ये समर्थनमस्ति शतां मैत्री पुनस्त्विदृशी एतेन वाक्येन उपरि वाक्यानां समर्थनं कृतमस्ति अत अत्र अर्थान्तरन्यासः अपि अस्ति सूर्यास्वैर्यदिमः सदैव सुभगा शार्दूल विक्रीडितम् इति अत्र छन्दसः लक्षणमस्ति। पुनः अग्रे श्लोकं पठामः। इतः स्वपीति केशवः कुलमितस्तदीयद्विषाम् इतश्च शरणार्थिनां शिखरिणां गणाशेरते इतोऽपि वडवानलः सह समस्त संवर्तकै रहो विततमूर्जितं भर्सहञ्च सिन्धोर्वपु। इतः स्वपीति केशवः कुलमितस्त्वदीयद्विषां नितश्च शरणार्थिनां शिखरिणां गणाशेरते इतोऽपि वड्वानलः सह समस्त संवर्तकै रहो विततमूर्जितं भर्सहञ्च सिन्धोर्वपुः। अत्र प्रसंगे अस्ति श्लोकस्य श्लोकेस्मिन् कवि भर्तृहरि महापुरुषाणां महत्तां वर्णयति महापुरुषाः कीदृशाः भवन्ति इति अत्र वर्णितमस्ति। अर्थान्तरन्यास पृथ्वी नामकम् अत्र छन्दः अस्ति अतः एवमेव अस्य गायनं भवति। पदच्छेदं कुर्मः इतः स्वपीति केशवः इतः तसिलन्तं पदम् स्वपीति क्रियापदम केशव इति कर्तृपदम कुलम इतः तदीय द्विषाम इतः त्वदीय तदीय सत्व संधि अस्ति तदीय द्विषाम मितश्च द्विषाम इतश्च इतः च सत्वश्चत्वम् अस्ति अत्र शरणार्थिनाम इनंत पदम षष्ठी बहुवचने शरणार्थिनाम शिखरिणाम गणाः शेरते लट् प्रथम पुरुष बहुवचने रूपम् अस्ति शेरते। इतः अपि उत्तरपूर्व संधि अस्ति वडवानलः वडवस्य अनलः वडवानलः षष्ठी समासे अस्ति अत्र सह समस्त संवर्तकैः तृतीया योग सहयोगे तृतीया अस्ति समस्त संवर्तकैः समस्ता चेते संवर्तकः समस्त संवर्तकः कर्मधारय समासे अपि अस्ति अत्र संवर्तकैः अहो ऋत्व संधि विततम ऊर्जितम भर सहम च सिंधोः वपु इति अत्र सामान्य पदच्छेदः। अन्वयं पश्यामः इतः केशवः स्वपीति इतः तदीय द्विषाम इतः कुलम तिष्ठति इतश्च शरणार्थिनां शिखरिणां गणाशेरते इतः अपि समस्त संवर्तकैः सह वडवानलः अहो सिंधोः वपु विततम ऊर्जितम हर सहमचे। अत्र व्याख्यानं कुर्मः
इतः नाम अस्मिन् भागे, एतस्मिन् भागे, एतस्मिन् देशे, केशव है अर्थात भगवान विष्णु कृष्ण है, स्वपीति शयनम करोति, सिंधो वपु अस्ति अत्र, सिंधु अस्ति समुद्र, समुद्रस्य शरीरम बहु विशालम विततम, बलशाली अस्ति, भार धारण क्षम अस्ति, इति अत्र सम्यक्तया वर्णितम अस्ति। तो एक समुद्रस्य सिंधोः एकस्मिन् देशे अस्मिन् भागे केशवः भगवान स्वपिति, भगवान विष्णु क्षीरसागरे भगवान विष्णु शयनं करोति, स्वपिति शयनं करोति शेते। इतः अस्मिन् देशे तदीय द्विषाम अर्थात विष्णोः द्वेषकर्तृणां शत्रुणां, तस्य शत्रुणां असुराणां कुलमस्ति, एकस्मिन् भागे शत्रवः निवसन्ति, समुद्रस्य एकस्मिन् देशे शत्रवः तिष्ठन्ति, तत्रैव तेषां कुलं विराजते। इतः एकस्मिन् भागे अस्मिन् देशे अन्यत्र च शरणार्थीनां शरणम् इच्छुकानां शरणाभिलाषुकाणां शिखरिणां मैनाक इत्यादि पर्वतानां, यदा इन्द्रात् भीताः भूत्वा मैनाकादयः पर्वताः समुद्रशरणम् आगताः आसन्, तेऽपि एकस्मिन् भागे तेषां गणाः समूहाः शेरते शयनं कुर्वन्ति। इतः अस्मिन् भागेऽपि समस्त संवर्तकैः, संवर्तक नाम मेघ, प्रलयकालिकाः मेघाः संवर्तकाः भवन्ति, तो समस्त प्रलयकालिकैः मेघैः सह साकं वडवानलः अर्थात् सागरस्य अग्निः, समुद्रस्य अग्निः तिष्ठति विराजते। अहो आश्चर्यं, सिंधोः अर्थात् सागरस्य वपूनां शरीरं विततम् अर्थात् विस्तृतं विशालं ऊर्जितं बलशाली बलान्वितं भरसहं भार धारण क्षमत्वं च विद्यते। प्रिय छात्राः, अत्र समुद्रस्य दृष्टान्त द्वारा बहु उत्तमा शिक्षा अस्माकं कृते दत्ता अस्ति, भवद्भ्यः सर्वेभ्यः अस्माकं सर्वेषां कृते च अत्यंत महत्वपूर्णा शिक्षा अत्र प्रदत्ता अस्ति। यथा समुद्रस्य परिधौ एकस्मिन् भागे भगवान विष्णु शयनं करोति, एकस्मिन् भागे असुराः तिष्ठन्ति, एकस्मिन् भागे शरणार्थिनः पर्वताः विराजन्ते, अपरस्मिन् एकस्मिन् भागे प्रलयकालिकाः मेघाः अपि विराजन्ते, पश्यन्तु समुद्रस्य शरीरं बहु विशालमस्ति, तत्र परस्परं विरोधिनः अपि तिष्ठन्ति, एवमेव अस्माकं जीवनं तु एकमेव अस्ति, किन्तु जीवने विविध परिस्थितयः आगच्छन्ति, एकस्मिन् एव मानवे कदाचित् पितृत्वं दृश्यते, कदाचित् भ्रातृत्वं, कदाचित् मित्रत्वं, कदाचित् शत्रुत्वं, सर्वविधाः विरोधिनः अपि परस्परं गुणाः दृश्यन्ते, किन्तु पुनरपि धैर्यं धारणीयं, धैर्यपूर्वकं यदि सर्वानपि गुणावदोषान् धारयति तर्हि सः सागरतुल्यः भवति, अस्माभिः सर्वैः सागरसमानता समुद्रतुल्यधीरता अपेक्षिता अस्ति। प्रियछात्राः, धैर्यं जीवने परमावश्यकमस्ति, तत्र बहवः विरोधिनः अपि एकस्मिन्नेव सागरस्य शरीरे विराजन्ते, किन्तु सः समुद्रः कदापि विचलितः न भवति, विपरीत परिस्थितौ अपि कदापि विचलनं न स्यात्, धैर्यं स्यात्, एतदेव एतेन श्लोकेन शिक्षते, शिक्षा दीयते। अस्य भावार्थे अस्ति, समुद्रस्य शरीरं बृहत् वर्तते, एतावत् विस्तृतं बलशाली वपुश्चापि अस्ति, अस्य प्रमाणं यत् एकत्र देशे भगवान् विष्णु शेते, अन्यत्र राक्षसानां समूहः निवसति, अन्यत्र च मैनाकादि पर्वताः तिष्ठन्ति, तथा एकत्र प्रलयकालिकैः मेघैः सह वडवानलोपि वाडवग्नि समुद्रस्य अग्न्यपि विराजते, एतत् सर्वं महत् आश्चर्यं विद्यते। महापुरुषाणाम् एतदेव वैशिष्ट्यमस्ति यत् ते महान्तः सन्ति, ते महापुरुषाः सागरवत् भवन्ति, सागरसमानाः भवन्ति, स्वस्मिन् सर्वं समाहूतं कुर्वन्ति। एतादृशः महापुरुषः एव अस्माकं प्रेरणास्रोतांसि सन्ति। अत्र व्याकरणम् इदं शब्दात् तस्य प्रत्ययकरणेन, इतः इति शब्दः भवति, द्विष धातु कृत् प्रत्ययकरणेन, द्विट् इति
प्रथमांतम पदमस्ति द्विट द्विड़ द्विशौ द्विषः द्विषं द्विशौ द्विषः द्विषा द्विड़भ्याम द्विड़भि द्विषे द्विड़भ्याम द्विड़भ्यः द्विषः द्विड़भ्याम द्विड़भ्यः द्विषः द्विशो द्विषाम षष्ठी बहुवचने अस्ति अत्र द्विषाम। शरणार्थीनाम अतैनिठनौ द्वारा शरण शब्दात् इनि प्रत्ययकरणेन शरण अर्थी अर्थ शब्दात् शरण अर्थी शरणार्थी दीर्घ संधि अस्ति तो अर्थी अर्थिनौ अर्थिनः अर्थिनम अर्थिनौ अर्थिन एवं षष्ठी बहुवचने अस्ति शरणार्थीनाम। शिखरिणाम अत्रापि इनि प्रत्ययान्तमस्ति शिखर शब्दात् अतैनिठनौ द्वारा इनि भवति शिखरी शिखरिणौ शिखरिणः एवं षष्ठी बहुवचने रूपम्। समस्त संवर्तकाः समस्ताश्च ते संवर्तका इति कर्मधारयस्य चर्चा अस्माभिः पूर्वं कृता एव। वीततम वि उपसर्ग तन धातु पे प्रत्यय विततः नपुंसकलिंगे विततम। ऊर्जितम ऊर्ज ऊर्क ऊर्ज और ऊर्जा शब्दात इतच प्रत्यय तदस्य संजातम तारकादिभिः इतच द्वारा इतच करणेन ऊर्जितम भवति। कोशः दामोदरो ऋषिकेशः केशवो माधव स्वहु इति पर्यायः। द्विड विपक्षाहिता मित्र दस्यु शात्र वशत्रवः इति परस्परं पर्यायः शत्रु इत्यस्य। महिद्रे शिखरी क्ष्माभृत महिद्रः शिखरी क्ष्माभृत क्ष्मानां पृथ्वी क्ष्मां विभर्ति तच्छील क्ष्माभृत उपसमासे। औरवस्तु वाडवे वडवानलः औरवः वाडवः वडवानलः परस्परं पर्यायः। संवर्तः प्रलय कल्प क्षय कल्पांत इत्यति इति पर्यायः सन्ति। पृथ्वी नामकम् अत्र छन्दः अर्थान्तर्न्यास अलङ्कारः यतो हि अन्तिमेन वाक्येन समर्थनं कृतमस्ति अर्थान्तर्न्यास अलङ्कारः अस्ति अत्र यतो हि अत्र विततम् ऊर्जितं भरसहं च सिन्धुर्वपु इति वाक्यद्वारा एतस्य पूर्ववाक्यानां समर्थनं कृतमस्ति। अतः प्रियछात्राः वयम् इदानीं विरमामः पुनः अग्रिमान् श्लोकान् स्वीकृत्य पुनः भवतां सविधौ उपस्थिता भवामः। तावद्भवद्भ्यः सर्वेभ्यः नमो नमः।